त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीय मामृतात्। ॐ मृत्युञ्जयाय रुद्राय नीलकण्ठाय सम्भवे अमृतेशाय सर्वाय महादेवाय ते नमः। रुद्रं वसुपतिं स्थाणं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युं करिष्यति। कालखण्डं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युं करिष्यति। अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युं करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युं करिष्यति। देवदेवं जगन्नाथं देवेशं ऋषभध्वजं नमामि शिरसा देवं किं नो मृत्युं करिष्यति। स्वर्गापवर्गदातारं सृष्टिसिद्ध्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युं करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युं करिष्यति। भस्मोस्तोलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युं करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युं करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युं करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युं करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युं करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररोगदान् नमामि शिरसा देवं किं नो मृत्युं करिष्यति। शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युं करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति। सत्यं सत्यं वदाम्यहं सत्यं सत्यं पुनर्सत्यं भुजष्टभुजमुच्यते। वेदाशास्त्रात् परं नास्ति न दैवं शङ्करात् परम्।